इन्दुकोटितेजकिरणसिन्धुभक्तवत्सलं नन्दनासु नन्दनेन्दु इन्दिराक्ष श्रीगुरुं गन्धमाल्य अक्षतादिवन्द बंद देव वन्दितं वन्दयामि बंद नारसिंहसरस्वतीश पाहि मां मोहपाश अन्धकारछायादूरभास्करम् आयताक्षपाहि श्रिया वल्लभेशनायकं सेव्यभक्तवृन्दवरद भूय भूय नमाम्यहम् वन्दयामि नारसिंह सरस्वतीशपाहि मां चित्तजादिवर्गशटकमत्तवारणाङ्कुशं तत्त्वसारशोभितात्मदत्तश्रियावल्लभम् उत्तमावतारभूतकर्तृभक्तवत्सलं वन्दयामि नारसिंह सरस्वतीश पाहि मां व्योम वायुतेज आपभूमि कामितार्थ श्रीगुरुं वन्दयामि नारसिंह सरस्वतीश पाहि मां पुण्डरीक आयताक्षकुण्डलेन्दु तेजसं चण्ड दण्डधारि श्रीगुरुं मण्डलीकमौलिमारतण्डभासिताननं वन्दयामि नारसिंह सरस्वतीश पाहि मां वेदशास्त्रस्तुत्यपाद आदिमूर्ति श्रीगुरुम् नादकलातीतकल्पपादपाय सेव्ययं सेव्यभक्तिवृन्द वरद भूय भूय न माम्यहं वृन्दयामि नारसिंहसरस्वतीश पाहि मां कष्टयोगतत्त्वनिष्टतुष्टज्ञाननवरिधिं कृष्णवेणितीरवास सङ्गमं कष्टदैन्यदूरभक्ततुष्टकाम्यदायकम् वन्दयामि नारसिंहसरस्वतीश पाहि मां नारसिंहसरस्वतीश नाम अष्टमौक्तिकं हारकृत्य शारदेन गङ्गाधर आत्मजं धारणीकदेवदीक्ष गुरुमूर्तितोषितं पुत्र पुत्रपौत्रदायकम् नारसिंह सरस्वतीश अष्टकं च यः पठेत् घोरसंसारसिन्धुतारणाख्यसाधनं सारज्ञानदीर्घ आयुः आरोग्यादिसम्पदं चारुवर्गकाम्यलाभवारं वारय जपेत् वन्दयामि नारसिंह सरस्वती पाहि मां वन्दयामि नारसिंह सरस्वती पाहि मां वन्दयामि नारसिंह सरस्वती पाहि माम् वन्दयामि नारसिंहसरस्वतीशपाहि माम्